नमः सर्वेभ्यः। अद्य समासवर्गस्य 15 पाठः। अस्माभिः समासस्य भिन्नप्रकाराः अधीताः। अद्य कांश्चन दीर्घसमासान् पश्यामः। यत्र बहूनां पदानां समासः भवति तत्र कथं क्रमशः द्वयोः पदयोः समासः क्रियते, कः क्रमः आश्रयणीयः इति ज्ञातुम् अद्य प्रयत्नं कुर्मः। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि, गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। समासानाम् अध्ययनम् अस्माभिः क्रियमाणमस्ति। गतवर्गे अव्ययीभावसमासस्य विषये ज्ञातवन्तः। अव्ययीभावसमासस्य सामान्यं स्वरूपम् एवं भवति। पूर्वपदम् अव्ययं भवति, उत्तरपदं सुबन्तं सामान्यं यत्किमपि सुबन्तं भवति इति सामान्यं स्वरूपं। तत्र षण्णाम् अव्ययानां समासाः अस्माभिः दृष्टाः। उप इति अव्ययं समीपार्थे उपयुज्यते। उपकृष्णं, कृष्णस्य समीपम् इत्यर्थः। अधि इति अव्ययम् आधारं बोधयति। अधिहरि इत्युक्ते हरौ इत्यर्थः। अनु इति अव्ययं पश्चात्, अत्र अक्षरदोषः अस्ति, पश्चात् न पश्चात् इति अर्थं बोधयति। योग्यता इत्यर्थमपि बोधयति। अनुगुरु, गुरोः पश्चात् इत्यर्थः। गुरोः योग्यम् इत्यपि अर्थः भवितुम् अर्हति। अनुगुरु इत्युक्ते अर्थद्वयमपि भवति। प्रसङ्गम् आश्रित्य एव अस्माभिः ज्ञातुं शक्यते। शिष्यः, शिष्ये अनुगुरु दृश्यते, नाम रूपस्य गुरोः योग्यता यथा गुरुः तथा शिष्यः इत्यपि वक्तुं शक्येत। गुरोः पश्चात् इत्यपि। एवमेव अनुरूपं, रूपस्य योग्यम्। अर्थं प्रकरणम् आश्रित्य विग्रहवाक्यं वक्तव्यम्। यथा इति अव्ययम् अनतिक्रमार्थे उपयुज्यते। यथामति, मतिम् अनतिक्रम्य, not exceeding the capacity of the intellect इत्यर्थः। यथाशक्ति, यथेच्छम् इत्यादीनि उदाहरणानि भवन्ति। प्रति इति अव्ययम् वीप्सार्थे, वीप्सा रिपिटिशन् इत्यर्थे उपयुज्यते। वृक्षं वृक्षं प्रति प्रतिवृक्षम्। निर् इति अव्ययम् अभावार्थे उपयुज्यते। विघ्नानाम् अभावः निर्विघ्नम् इति भवति। तत्र अव्ययीभावसमासस्य अन्ये केचन विशेषांशाः अपि ज्ञाताः। अव्ययस्य सुबन्तेन समासः प्रायेण। समस्तपदम् अव्ययं भवति। केनचित् पृष्टं कथं भेदः ज्ञातुं शक्यते अव्ययीभावसमासस्य प्रादि तत्पुरुषस्य च इति केनचित् पृष्टम्। एतदेव मुख्यं चिह्नं भवितुम् अर्हति। At this stage, actual separation between samasas can be done only based on meaning. अर्थम् आश्रित्य एव वस्तुतः वक्तव्यं, किन्तु अभिज्ञानार्थं, for identification, you can also use this. In अव्ययी भाव समस्तपदम् अव्ययं भवति। अतः यथा निर्विघ्नं, प्रतिवृक्षम्, अनुरूपम् इत्यादि अव्ययत्वेन यत्र प्रयोगः दृश्यते, which is the amanta for akarantas and just the pratipadika for other swarantas, tada प्रायेण अव्ययीभावसमासः भवति। यत्र तु लिङ्गान्तरेण प्रयोगः भवति, निर्विघ्नः, निष्कौशाम्बिः, प्राचार्यः इत्यादि यत्र भिन्नलिङ्गता भवति तत्र अव्ययीभावः न। Okay, so that is the
general means of identification of or rather distinguishing between Avyayi Bhava Samasa and the Pradi Samasas. In Pradi Tatpurusha, you will have all three lingas, but usually we use in pullinga. Samanyatah vishishya parikshayam pullingasya eva udaharanam diyate. Okay, we generally exemplify that in pullinga, whereas in Avyayi Bhava Samasa, the samasta pada is an avyaya. Okay, avyaya and napumsaka. Avyayi Bhava Samasa is an napumsaka linga avyaya. Even though there is no difference in linga, for the forms there is a sutra which gives Avyayi Bhava Samasa as Napumsakalinga. So the form will not change. It will either you will have that at the end, or you will hear just that plain or blank Pratipadika like Hari, Guru, Mati, etc. Okay. So that is one way of identifying Avyayi Bhava Samasa. Samasta padam sarvada avyayam bhavati. पूर्वपदार्थस्य प्राधान्यं भवति वस्तुतः एषः एव अंशः निर्विघ्नम् इत्युक्ते कार्यक्रमे निर्विघ्नं भवतु अद्यापि वर्गे अग्रे पश्यामः नाम विघ्नस्य अभावः भवतु इति अभावस्य प्राधान्यं कार्यक्रमः निर्विघ्नः भवतु इत्युक्ते निर्गतः विघ्नः यस्मात् सः निर्विघ्नः कार्यक्रमः इति अन्यस्य विशेषणं तत्र अन्यपदार्थस्य प्राधान्यम् एवं अर्थस्य प्राधान्यम् आश्रित्य समासेषु भेदः वक्तुं शक्यते अपरञ्च अव्ययी भावसमासः नित्यसमासः इति कथ्यते अर्थात् तत्र उपकृष्णम् इत्युक्ते कृष्णस्य उप इत्यादि तैरेव पदैः विग्रहवाक्यं वक्तुं न शक्यते तमर्थं बोधयितुम् अन्यस्य पदस्य प्रयोगः क्रियते यथा कृष्णस्य समीपं गुरोः पश्चात् इत्यादि पदान्तरस्य प्रयोगं कृत्वा विग्रहवाक्यम् उच्यते अव्ययी भावसमासे रूपाणि कथं भवन्ति इत्यपि दृष्टवन्तः अम् इति अन्ते श्रूयते यदि अकारान्ताः शब्दाः अथवा व्यञ्जनान्ताः दिस् इस् नाट् एन् सार्वत्रिकः नियमः न बहूनां व्यञ्जनान्तानाम् एवं अकारान्तानां तु सर्वदा अम् इति अन्ते श्रूयते अन्य स्वरान्तानां शब्दानां ह्रस्वः भवति अधिनदि अधिवधु इत्यादि ह्रस्वस्वरः अन्ते श्रूयते इति अव्ययी भावस्य रूपं भवति अग्रे गच्छामः we have almost reached the end of samasa prakarana समासः प्राधान्येन चतुर्विधः भवति अव्ययी भावः तत्पुरुषः बहुव्रीहिः द्वन्द्वः इति अव्ययी भावे केषाञ्चित् अर्थानाम् उदाहरणानि दृष्टानि तत्पुरुषः सविस्तरम् अधीतः सामान्य तत्पुरुषः तत्र सप्त प्रभेदाः कर्मधारयः तस्य प्रभेदाः द्विगुः तस्य प्रभेदाः नै प्रभृतयः पञ्च सर्वेपि समासाः अधीताः बहुव्रीहौ समानाधिकरण बहुव्रीहिः अन्ये च केचन प्रभेदाः दृष्टाः द्वन्द्वः द्विविधः इतरेतरः समाहारः सर्वेषामपि समासानां सामान्यनियमाः ज्ञाताः अद्य कांश्चन विशेषनियमान् अथवा विशेषविषयान् वक्तुमिच्छामि तत्र कोविदपुस्तके एतदनन्तरं समासनियमाः इति किञ्चित् दृश्यते so they give rules followed in samasa such as you have to retain the pratipadika form for the padas or you have to do nalopa for nakarantas etc all those we have already covered during the samasas te sarvepi niyamaah tatra tatra yatra apekshitam tatra asmabhihi drishtaah eva अतिरिच्य ये अंशाः सन्ति तान् वदामि अयम् अंशः तु पुनः पुनः प्रथमवर्गादपि आरभ्य मया उच्यमानः अस्ति इट इस् द मोस्ट क्रूशियल पॉइंट ऑफ समासस् अस्य उदाहरणानि अपि पुस्तके बहूनि सन्ति अतः पुनरेकवारं वदामि अर्थानुगुणं समासः एकं समस्तपदं दृष्ट्वा अयमेव समासः इति वक्तुं न शक्यते
So you cannot just look at a samastapada and decide it is this samasa. You have to look at the prayoga along with the context. तस्मिन् प्रसंगे कः अर्थः इति दृष्ट्वा एव विग्रहवाक्यं समासनाम च वक्तव्यम्. तत्र यथा उक्तं प्रथमवर्गे एव लोकनाथः इति उदाहरणं दृष्टम्. अहं च त्वं च राजेन्द्र लोकनाथा उभावपि बहुव्रीहिरहं राजन् षष्ठी तत्पुरुषो भवान् इति. तादृशानि अन्यान्यपि बहूनि उदाहरणानि सन्ति. यथा पीताम्बर इति अस्ति समस्तपदम्. सामान्यतः पीताम्बर इति दृष्ट्वा वयं पीतम् अम्बरं यस्य इत्येव वदामः, किन्तु तदेव भवेत् इति नास्ति. पीताम्बरं विष्णुं नमस्कुरु इत्युक्ते तत्र पीतम् अम्बरं यस्य सः पीताम्बरः विष्णुः इति बहुव्रीहि समासः. मम पीताम्बरं न दृश्यते इत्युक्ते कः अर्थः? पीतम् अम्बरं, पीतं च तत् अम्बरं च पीताम्बरम् इत्यत्र कर्मधारय समासः. कस्य प्राधान्यं? पीतम् अम्बरम् इत्यत्र उत्तरपदार्थस्य अम्बरस्य, अम्बरम् इत्युक्ते वस्त्रं, वस्त्रस्य प्राधान्यं. मम वस्त्रं न दृश्यते इत्यर्थः. अतः उत्तरपदार्थप्रधानः तत्पुरुषः, तत्पुरुषः समानाधिकरणः कर्मधारयः इति कर्मधारय समासः भवति. पीताम्बरं विष्णुं नमस्कुरु इत्युक्ते वस्त्रस्य नमस्कारः न, यस्य पीतम् अम्बरं भवति तस्य विष्णोः वन्दनम् इत्यतः अन्यपदार्थप्राधान्यात् बहुव्रीहि समासः. एवमेव अपुत्र इत्यस्ति. कः अर्थः? मातापित्रोः सेवां यः न करोति सः अपुत्रः. यः पित्रोः सेवां न करोति सः पुत्रः एव न. तर्हि न पुत्रः अपुत्रः इत्यत्र नै तत्पुरुष समासः. यत्र तु राजा दशरथः अपुत्रः आसीत् इति उच्यते, सः पुत्रः न इत्यर्थः न, तस्य पुत्राः न आसन्. न विद्यते पुत्रः यस्य सः अपुत्रः इति बहुव्रीहि समासः. एतावदेव न, तव कुले अपुत्रमस्तु इति महर्षिः शप्तवान्. अत्र कः अर्थः? तव कुले पुत्राणाम् अभावः अस्तु, पुत्रोत्पत्तिः मा भूत् इत्यर्थे अपुत्रम् इति अव्ययीभावसमासः अपि भवितुम् अर्हति. नै इति अव्ययस्य. दिस् इस् रेर् बट् इट् इस् आल्सो पासिबल्. ओके, सो अत्र अपुत्र इत्यस्यैव कस्य प्राधान्यं कः अर्थः इति दृष्ट्वा बहुधा विग्रहः वक्तुं शक्यते. अयम् अंशः मया इतोपि अधिकतया न उच्यते, यतोहि almost in every class we have been stressing it is a key point of samasa. Artham vina samasasya vigrahasya va kathanam na shakyate. So with practice you will know. The problem comes when if you are looking only at the pada individually, then you have a problem because you will get confused. किन्तु वाक्ये यदा प्रयोगः क्रियते, यदा वाक्ये समासाः पठ्यन्ते, तत्र सन्देहस्य अवकाशः न भवति. So in 99% of cases, if you have a sentence, you cannot get confused about a samasa because the meaning is very clear. The confusion arises only when we are looking only at the words. अभ्यासकाले किं कुर्मः? केवलं पदानि पश्यामः, तत्र सन्देहः भवति. किन्तु यथा यथा अभ्यासं कृत्वा वाक्येषु प्रयोगः क्रियते, वाक्यानाम् अध्ययनं क्रियते, सन्देहनिवारणं भविष्यति. अयम् अंशः तु मनसि निधातव्यः. अर्थः प्रधानम्, अन्यत् किमपि न प्रधानं समासे. So it is the artha which is the key factor. Okay, so actually while doing samasas you should try to do it instinctively, as in you know the meaning. First give the vigraha, what is the meaning which fits, then you can think about okay which samasa, what is the rule and so on.
Okay, so saha atyantam sulabha kramaha samasasya. You may go wrong sometimes, but if you are good in the language, if you can understand the samasa, that is 80% of the work done. What samasa, even if you don't know, it is okay. If you can understand, this is the meaning. Asmin arthe asya padasya prayogah tadeva pradhanam bhavati tadadharenaiva vigrahah tadadharenaiva samasa nirnayah. अग्रिमः अंशः दीर्घसमासाः. एतदपि किञ्चित् दृष्टम्. संस्कृतभाषायाः इदं महद्वैशिष्ट्यमस्ति यत्र दीर्घानां समस्तपदानां प्रयोगः क्रियते. तत्र समासकथनं कथम् इति चेत् सर्वदा द्वन्द्वसमासं विहाय अन्यत्र सर्वत्रापि द्वयोः समासः इति नियमः. So except dvandva and very rare cases of bahuvrihi, the general rule is you can combine only two words in a samasa. So whatever the number of words, you have to take it first two and then that compound word with the next, that compound with the next, and so on. उदाहरणानि कानिचित् पश्यामः. राम रावण युद्धम् इत्यस्ति. आदौ किं करणीयं यत्र दीर्घः समासः भवति तत्र कति अवयवपदानि सन्ति इति द्रष्टव्यं. किं किम् अस्ति अत्र? राम रावण युद्धं त्रीणि पदानि सन्ति. त्रीणि पदानि चेत् कति समासाः? द्वौ समासौ. So the number of words minus 1 because you will take 2 first time and then you keep on adding 1. So the number of samasas or the number of steps is always, that is excepting dvandva, bahupada dvandva. So it is always 1 less than the number of words. If there are 3 words in the samastapada, you have to do 2 samasas, that is take it in 2 steps. Katham bhavati? Ramaha cha Ravanaha cha Rama Ravanau. Adau dvandva samasah. Anantaram Rama Ravanayoh yuddham Rama Ravana yuddham iti shashthi tatpurusha samasah. So Ramascha Ravanascha Rama Ravanau Rama Ravanayor yuddham iti dvau samasau. You have to do samasa in 2 steps. So what happens if you add one more word? Rama Ravana yuddha katha. Atra kati padani santi? Rama Ravana yuddha katha. Chatvari padani santi. Ataha trayaha samasaha bhavanti. Chatvari padani trayaha samasaha. So you have to solve this in 3 steps. Kim prathamam dvayam samanam. Ramascha Ravanascha Rama Ravanau Rama Ravanayoh yuddham Rama Ravana yuddham. So the story of the battle of Rama and Ravana. So Rama and Ravana is dvandva. War or battle of Rama and Ravana is shashthi tatpurusha. The story of the battle of Rama and Ravana. Rama Ravana yuddhasya katha iti shashthi tatpurusha. 3 steps. Dvandva, shashthi tatpurusha, again shashthi tatpurusha. You can have the same samasa repeating. There is no restriction that you have to use one samasa only one time or anything. You can do, I mean, if you have 6 steps, it can all be shashthi tatpurusha. Okay, we will see one example later. So it need not be different samasas. It need not be the same also. It depends purely on the meaning. Kaha samasaha iti. Okay. So idanim chatvari padani santi trayaha samasaha. Itopi dirgham kartum shakyate va? Rama Ravana yuddha katha preritani. Rama Ravana yuddha katha preritani. Pancha padani santi. Tarhi kati samasaha?
चत्वारः समासाः. Oh, sorry, there is a mistake here. So that is पञ्च पदानि सन्ति, अतः चत्वारः समासाः अत्र भवन्ति. एतावत् उक्तं. रामश्च रावणश्च रामरावणौ, रामरावणयोर्युद्धं, रामरावणयुद्धस्य कथा. प्रेरित, प्रेरित is inspired, inspired by the story of the battle of Rama and Ravana. So inspired by, एतत् कर्तुं शक्यते. At the initial stages you can try to go through English for the vibhakti. Okay, so sometimes it may not work, but many times Angla अर्थः ज्ञायते चेत् समासः वक्तुं शक्यते. So as I said, the story of battle, कथा, युद्धस्य कथा, battle of Rama and Ravana. So Rama Ravanayoः युद्धं, Rama and Ravana, रामः च रावणः च. अर्थमाश्रित्य समासः उच्यते इत्यतः if you understand through English also, most of the times you will be able to give the correct vigraha. So now what does it say? Inspired by the story. तर्हि राम रावण युद्ध कथया प्रेरितानि. तृतीया तत्पुरुष समासः. राम रावण युद्ध कथा प्रेरितानि. द्वन्द्वः, षष्ठी तत्पुरुषः, पुनः षष्ठी तत्पुरुषः, ततः तृतीया तत्पुरुषः. इतोपि किमपि योजयितुं शक्यते वा? राम रावण युद्ध कथा प्रेरित काव्यानि. राम रावण युद्ध कथा प्रेरित काव्य. षट् पदानि सन्ति, अतः पञ्च समासाः भवन्ति. Okay, so we have solved the first four. So inspired by, so what does it mean? Kavyas, poems which are inspired by. So the poems are inspired. Samanadhikaranyam asti. So Rama Ravana Yuddha Katha Preritani Kavyani iti Karmadharaya Samasaha. एवं इतोपि योजयितुं शक्यते. This is how they do. यदा काव्यानि पठामः तत्र बहु दीर्घानि पदानि दृश्यन्ते, किन्तु किं, we just keep on adding. So you can try doing this. So according to meaning we can keep on making longer words. Okay, अयम् एकः अंशः. अपरः अंशः अस्ति दीर्घसमासे. It is not always from left to right. Okay, सर्वदा प्रथमपदात् आरभ्य अनन्तरं द्वितीयपदस्य अनन्तरं तृतीयस्य इति योजनं न भवति. कदाचित् भवति, कदाचित् तु तथा न भवति. So then again depending on the meaning. Okay, for example you have Kerala Rajya Mukhyamantri इति समासः अस्ति. कति पदानि सन्ति? केरला राज्य मुख्यमन्त्री. चत्वारि पदानि सन्ति, अतः त्रयः समासाः वक्तव्याः. किमस्ति? There is Kerala राज्य. केरला इति राज्यस्य नाम, अतः केरलम् इति राज्यं. संभावना पूर्वपद कर्मधारय समासः. केरलम् इति राज्यं, Kerala राज्यं. But after this you cannot say Kerala Rajyasya Mukhyaha, because Mukhyamantri is a component. Mukhyaha, Mantri, Mukhyamantri. Okay, so tatra punaha karmadharayah, visheshana purvapada karmadharayah. Mukhyaha, Mantri, Mukhyamantri. Idanim Kerala Rajyasya Mukhyamantri iti षष्ठी तत्पुरुष समासः. So it is not always you have to join 1 plus 2 and then that plus 3 and all. It depends on the meaning. Atra katham sulabhataya kartum shakyate iti chet, first look at the meaning. What are you getting? The Chief Minister of Kerala. That is what we mean. So what we can do is, for practice, look at the meaning and get the two parts first. What is it? The Chief Minister of Kerala state.
So Kerala Rajyasya Mukhyamantri, that is the final step. That is, you take the whole, split it into two. Okay. So Kerala Rajyasya Mukhyamantri iti षष्ठी तत्पुरुषः. इदानीम् अत्र केरल राज्य इत्यत्र पदद्वयम् अस्ति, अतः तस्य भेदः करणीयः. मुख्यमन्त्री इत्यत्रापि पदद्वयम् अस्ति, तस्य छेदः करणीयः. सो मुख्यमन्त्री इत्युक्ते किम्? मुख्यः मन्त्री, मुख्यमन्त्री कर्मधारयः. केरल राज्यम् इत्युक्ते किम्? केरलम् इति राज्यं, केरल राज्यं कर्मधारयः. So while splitting, you have to go according to the meaning. Okay, so artham ashritya uchyate chet saralyam bhavati. Okay, so split it into the two main parts, and then each of those parts, if required, you can go on splitting further. मन्त्रीणां मुख्यः मुख्यमन्त्री भवति वा इति चेत् न भवति, सः मन्त्रिमुख्यः भवति. मन्त्रीणां मुख्यः इति समासः क्रियते चेत् षष्ठी तत्पुरुषः मन्त्रिमुख्यः इति भवति. अर्थः समानः स्यात्, किन्तु चीफ् मिनिस्टर् इत्यर्थे मुख्यमन्त्री इति शब्दः एव प्रसिद्धः. इदानीम् अग्रिमं पदमस्ति, अस्य प्रयत्नं कुर्मः. नाकाधिपसभाभवनमध्यम्. नाक अधिप सभाभवनमध्यम्. नाक इत्युक्ते स्वर्गः इत्यर्थः. अधिपः राजा, the king of Swarga. Sabha bhavanam. Sabha is assembly, bhavana is the building, madhyam is in middle. So pancha padani santi, chatvaraha samasaha karaniyaha. So how do we split it? What does it mean? In the middle of something. Tavattu jnayate. Kasyachit madhyam. Kasya madhyam? The whole thing you can take. So Nakadhipa Sabha Bhavanasya Madhyam. That is clear. In the middle of something. So of what? Of the rest. So Nakadhipa Sabha Bhavanasya Madhyam iti षष्ठी तत्पुरुषः. इदानीं मध्यम इति एकमेव पदम. There is no further split. Here you have नाकाधिप सभाभवनस्य. So सभाभवनम iti ज्ञायते. It is the assembly building. So of whom? Nakadhipa, the king of heaven. अतः नाकाधिपस्य सभाभवनम. तत्र पुनः षष्ठी तत्पुरुषः. Now नाकाधिप इत्यत्रापि पदद्वयम् अस्ति, सभाभवनम् इत्यत्रापि पदद्वयम् अस्ति. We will split both of them. So सभाभवनम्, सभायाः भवनं, सभाभवनम्, the building of assembly. So षष्ठी तत्पुरुष. नाकाधिपः, नाकस्य अधिपः नाकाधिपः, षष्ठी तत्पुरुषः. So sometimes rather than splitting to as in start, don't start from the first and try to go. Try to understand the meaning of the words. So first split into components, understand what each component means, and then try to give a break it up step by step. So first make two, and then within that whatever is the samasa you can try to break it. Abhyasena siddhyati. Sarveshu padeshu, there is no formula to say okay you do this, because it depends on meaning. You have to try to understand what it means and then go stepwise. Okay. एवं दीर्घसमासाः अभ्यासेन अग्रे सिद्ध्यन्ति. संस्कृतस्य यथा मया उक्तं, संस्कृतभाषायाः वैशिष्ट्यं, यूनिक एस्पेक्ट्स इति यदुच्यते तत्र बहु मुख्यं भवति दीर्घसमासाः. Okay, it's a very prominent feature of Sanskrit and a very unique feature because you can go to any length. Okay, उदाहरणार्थमेव दृश्यते. अत्र विग्रहवाक्यस्य चर्चा न क्रियते. Just to give a sample of how many words can we have in a samasa. Okay. अत्र ललिता अष्टोत्तर शतनामावलिः बहवः जानीयुः. तत्र प्रायेण सर्वाण्यपि पदानि दीर्घसमासयुक्तानि. रजताचल शृंगाग्र मध्यस्थायै नमो नमः. हिमाचल महावंश पावनायै नमो नमः. हिमा
अचल महावंश पावना पञ्च पदानि सन्ति। इतोपि दीर्घं किमपि ज्ञायते वा? ललिता सहस्रनामस्तोत्रं पश्यामः चेत् देवर्षिगणसङ्घात स्तूयमानात्म वैभवा। देव ऋषि गण संघात स्तूयमान आत्म वैभवा। सप्त पदानि सन्ति, एकमेव पदं, फाइनली इट इज अ सिंगल वर्ड। इतोपि अग्रे गच्छामः। शिवताण्डवस्तोत्रम् इति एकमस्ति, रावणकृतम् इति वदन्ति शिवताण्डवस्तोत्रं। तत्र जटाकटाः सम्भ्रम भ्रमन्निलिम्प निर्झरी विलोल वीचि वल्लरी विराजमान मूर्धनि इति एकं पदम्। जटा कटाः सम्भ्रम भ्रमन् निलिम्प, भ्रमत् इति भवति, निलिम्प निर्झरी विलोल वीचि वल्लरी विराजमान मूर्धनि। एकादश पदानि सन्ति अत्र समासे। अतः अत्र अस्य समासः वक्तव्यः चेत् 10 समासाः वक्तव्याः भवन्ति। इतोपि अग्रे गच्छामः चेत् श्यामलादण्डकम् इति प्रसिद्धमस्ति, कालिदासकृतम् इति वदन्ति, न ज्ञायते। तथापि तत्र सुधासमुद्रान्तरुद्यन् मणिद्वीप संरूढ बिल्वाटवी मध्य कल्पद्रुमाकल्प कादम्ब कान्तार वासप्रिये। 17 पदानि सन्ति अत्र समस्तपदे। संबोधनं, तस्याः संबोधनं, प्रिया, she who likes, what does she like? Kantara vasa, staying in the Kantara forest of Kadamba Vrikshas and so on. Okay. So evam 17 padani santi. But this is nothing. I mean, there is still much more longer samasas. So if you have read the Raghuvira Gadya, etattu Raghuvira Gadyam iti Vedanta Deshikaihi pranitam. जड किरण शकलधर जटिल नटपति मकुट नटन पटु विबुध सरिदति बहुल मधुगलन ललित पद नलिन रज उपमृदित निज वृजिन जहदुपल तनु रुचिर परम मुनिवर युवति नुत इति एकं पदं। तत्र 33 पदानि सन्ति समासः। So there are 33 words, so 32 stepped samasa. And even this is not like the ultimate. If you go to the Gadya Kavyas of Dandi or Bana, you'll have one word which is filling pages. But the thing is, if you look at it, all the components are small. You should never ever get frightened of a long samasa. However long the samasa, the component words are all very short. You look at any of these, the maximum number of letters in a single word, in a single component is probably 4. You won't have single words which are longer, 4 or maybe 5, very, very rare. Mostly if you look at here, everything is either 2 letter or 3 letter. And all these words are simple. Jada, Kirana, Shakala, Dhara, Jatila, all of them you can understand easily. Okay, it is just putting together them. So यदि समासानां ज्ञानं प्राप्यते तर्हि भाषा अत्यन्तं सुलभा भवति. You can very easily attack anything in Samskrita if you know samasas. And samasas are also easy. Okay, it just requires practice. That is the only thing, and understanding the meaning. If you understand the individual components, if you sit with this for some time, all these are very small words. Ramasya visheshanamidam. Munivara yuvati. Munivarasya patni. Taya nutaha. Ka munivara patni. Who is the munivara patni who saluted Rama? Ahalya. Okay, so he is referring to Ahalya. And there is Jahat Upala Tanu. Upala is a stone. Tanu is body. She who had a stone body, she left her stone body, etc. So each word is actually very simple. Sarveshu eteshu samaseshu padani yani bhavanti tani laghu padani eva bhavanti sarala padani eva bhavanti. It's not like English where you will have a single word which is very long. Say there is a 30-letter word which you cannot understand unless you know the word itself. Samasaha tatha na.
तत्र पृथक् पृथक् लघु लघु पदानि भवन्ति, तेषाम् अर्थम् अवगत्य कथं योजनीयम् इति जानीमः चेत् भाषापाटवं बहुधा वर्धते. Okay? So one way of mastering the Sanskrit language is by learning samasas. It doesn't happen in a day, it doesn't happen in a week, nor even in the 6 months of Kovida. किन्तु अत्र पुनः पुनः वयम् अभ्यासं कुर्मः चेत् निश्चयेन सिद्ध्यति. अग्रे अत्यन्तं लघु अंशद्वयमेव अस्ति समासे, उत्तरपदविशेषाः इति. अस्माभिः दृष्टं यदा महत् इति शब्दः पूर्वपदं भवति तत्र महा इति आकारान्तं भवति, सः पूर्वपदविशेषः इति उच्यते. एवमेव उत्तरपदे कदाचित् परिवर्तनं दृश्यते. We see a change in a word when it takes part in a samasa. One of the very common famous examples is this. Rajan shabdah नकारान्तः, राजा राजानौ राजानः सर्वे जानीमः. तत्पुरुष समासे अयं शब्दः अकारान्तः भवति. देवानां राजा देवराजः, यथा रामः एवं राजः, देवराजः देवराजौ देवराजाः. महान् राजा महाराजः. एवं राजन् शब्दः तत्पुरुष समासे, when it is part of a तत्पुरुष समास, it becomes अकारान्त. वस्तुतः तत्र पाणिनीय व्याकरणं पश्यामः चेत् समासान्त प्रत्ययाः इति भवन्ति. समासस्य अन्ते केषाञ्चित् प्रत्ययानां योजनं क्रियते येन तत्र परिवर्तनं भवति. सो अत्रापि तादृशः प्रत्ययः अस्ति. राजन् देवराजन् इति प्रातिपदिकं भवति, तत्र राजन् इत्यस्य स्थाने राज इति अकारान्तं भवति. समानरीत्या सखी शब्दः इकारान्तः सखी शब्दः, सखा सखायौ सखायः इति रूपं. सः शब्दः अपि तत्पुरुष समासे अकारान्तः भवति. कृष्णस्य सखा, फ्रेंड ऑफ कृष्ण, कृष्ण सखः. आप्तः सखा, a close friend, आप्त सखः. एवं राजन् शब्दः सखी शब्दः च समासे अन्ते अकारान्तः भवति. अस्मिन् स्तरे तु एतावदेव दीयते. Okay, but if you look at our samasa product, maya आदौ अपि उक्तमासीत्, so we have a product called samasa. Okay, so there you have a detailed explanation of all kinds of samasas. Tatra etadrisha visheshamshanam api उल्लेखः क्रियते. Okay, so whoever wants to know more about samasas, there is a lot more to be known about samasas. You can learn. I mean, as you keep on going, you will learn. Tatra darshayitum ichchami. तत्र विशेष नियमाः इति अस्ति. तत्र पश्यन्ति चेत् पूर्वपदे के विशेषाः भवन्ति, उत्तरपदे के विशेषाः भवन्ति. तत्रापि केचन नियमाः सर्वेषु समासेषु भवन्ति, केचन नियमाः तस्मिन् तस्मिन् भिन्नेषु समासेषु भवन्ति. उदाहरणम् अत्र पश्यामः चेत् एतत् सर्वमपि भवति. राजन् शब्दः अस्ति, तत्पुरुष समासे राजन् शब्दः अस्ति चेत् राजन् इत्यस्य स्थाने राज इति अकारान्तस्य प्रयोगः भवति. एवमेव सखी शब्दः अस्ति, अहन् शब्दः, गो शब्दः. So there is a long list of words which are modified when they become part of a samasa. उत्तरपदे भवन्ति, पूर्वपदे अपि विशेष नियमाः सन्ति. महत् शब्दस्य दृष्टं, महा इति आकारान्तः भवति. एतदपि दृष्टम् अस्माभिः. कर्मधारय समासे भाषितपुंस्कः स्त्रीलिङ्ग शब्दः अस्ति चेत् पुल्लिङ्गे यथा तथा प्रयोगः भवति. तद् दृष्टवन्तः. बहुव्रीहि समासे अपि पुल्लिङ्गवत् प्रयोगः भवति. एवं द्वन्द्व समासे ऋकारान्त शब्दः अस्ति चेत् आकारः भवति. सो मातृ पितृ इत्यस्ति, तत्र माता पितृ इति भवति. सः विशेषः. वस्तुतः मातृ पितृ इति प्रातिपदिकं, किन्तु माता पितृ इति भवति.
कुत्रचित् न भवति इत्यादि बहवः नियमाः सन्ति। एते नियमाः इतः ज्ञातुं शक्यन्ते। सर्वेषां समासानां विवरणं तु अस्ति. So you will see examples for all samasas, all subtypes. उदाहरणानि भवन्ति, वाक्ये कथं प्रयोगः कर्तव्यः, के नियमाः इति सर्वमपि अस्ति. There are also exercises and games. यथा अत्र दर्शयामि, समासपरम्परा अद्य दृष्टवन्तः दीर्घसमासाः भवन्ति. तत्र कथं क्रमशः समासः क्रियते. पशुपतिशिरः इत्यस्ति. आदौ किं भवति, पशुपतिः वा पतिशिरः वा. अत्र अर्थः अपि दत्तः, द हेड ऑफ लॉर्ड ऑफ एनिमल्स. सो लॉर्ड ऑफ एनिमल्स इत्यस्ति. पशुपतिः कः समासः, पशूनां पतिः, षष्ठी तत्पुरुष समासः. ततः कः विग्रहः, पशुपतिः इत्यस्य कः विग्रहः, पशूनां पतिः पशुपतिः इति विग्रहः भवति. इफ यू आर नॉट एबल टू सी. ततः पशुपतिशिरः कथं विग्रहः, पशुपतेः शिरः पशुपतिशिरः. तत्र कः समासः, षष्ठी तत्पुरुषः. एवं यत्र समास दीर्घसमासाः भवन्ति तेषां क्रीडाः सन्ति, पदबन्धः अस्ति. So there is crossword based on samasas. So vigrahavakyam diyate, the clues are in vigrahavakya. You have to give the answers, select the answers from the letters given. Okay. So एवं बहुव्रीहि समासस्य चित्रक्रीडा भवति. यथा दुर्गायाः विशेषणानि अत्र सन्ति. सर्वे अपि बहुव्रीहि समासाः. कः विग्रहः, मन्दस्मिता इत्युक्ते किं, यस्य स्मित, हू हैज अ स्माइल, अ लाइट स्माइल. हतदानवा इत्यादि भवति. अतः अस्य आधारेण समासे अग्रे अपि अभ्यासं कर्तुं शक्नुवन्ति. How to get this PDF file iti prashnah. This is not a PDF. This one is a product. Okay, we have a product called Samasa. So if you visit our website in digitalsanskritguru.com, you can get the Samasa. There is an online version available, so you can use it. Agre gacchamaha. अत्र समासाः दृष्टाः, अर्थम् आश्रित्य समासः कर्तव्यः इति अद्य ज्ञातवन्तः. So samasa can have different vigrahas. A samastapada can have different vigrahas based on the artha. दीर्घ समासेषु कथं विग्रहवाक्यं वक्तव्यम् इति दृष्टवन्तः. उत्तरपदे विशेषाः, राजन् शब्दस्य अकारान्तत्वम् एवं सखि शब्दस्य अकारान्तत्वं दृष्टवन्तः. अत्र समासाः समाप्ताः. So samasa is a major part of कोविद. आदौ मया उक्तमासीत् समासस्य अध्ययनं कथं क्रियते. आदौ सामान्यज्ञानम्, उदाहरणानि, to recognize the pattern among different samastapadas, tadasmabhihi kritam. Tatah sadrishanam udaharananam abhyasah. Idanim prayah 15 vargan yavat samasan adhitavantah. Prativargam abhyasaah api asmabhihi kritaah. Agre kim karaniyam, kavyeshu athava grantheshu prayuktanam samasanam vimarshah. Whenever you study any text, any kavya, you have to try to split the samasa. Raghuvamshe kriyamanamasti. Sarvatrapi ayam abhyasah kartavyah. Yatra yatra samastapadam drishyate kaha vigrahaha kaha samasah iti. Agre itopi anya samasaha bhaveyuh. We have not studied all samasas. Yatra nutanataya samasaha jnayante vyakhyanatah athava गुरोः ज्ञायन्ते तेषां किं पैटर्न भवति. पुनः तत्र पैटर्न रिकग्निशन तेषाम् अभ्यासः इत्येवं क्रमेण समासानाम् अध्ययनम् अनुवर्तयितुं शक्यते.
गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो. Okay, so there are a few questions about the product. Is the Samasa an app? No, we don't have an app yet. We have only the Sandhi as app. We are planning to do it, but right now it is only available either as a CD or on online version. Okay, does the CD work on MacBook? Probably not. It is a Windows. The safest that which will work on all systems will be the web version. We have an online version which works through the browser. Okay, so that should work on all systems. गतवर्गस्य अभ्यासविषये कश्चन प्रश्नः अस्ति. गोष्पदी इत्यत्र षकारः कथं भवति? तत्र विशेषनियमः अस्ति. गोष्पदीकृतवाराशिं तत्र गोः पदम् इत्यर्थे गोपद इति भवेत्. तत्र विशिष्य नियमः अस्ति. गोशब्दस्य परशब्दे परे तत्र षत्वं सुडागमः भवति इति. अतः it's a special rule which helps it to make it goshpada. Can you please tell me what is the moola dhatu form of prapnoti? Pra ap apl vyaptau iti dhatuः. अन्ये केऽपि प्रश्नाः सन्ति वा? Have I left anything else? निरामयम् इत्यस्य कः अर्थः? आमयानाम् अभावः. Absence of diseases is निरामयम्. अन्यः प्रश्नः. अव्यय generally means no linga vachana purusha. Avyaya does not mean no linga. सदृशं त्रिषु लिंगेषु सर्वासु च विभक्तिषु वचनेषु च सर्वेषु यत् न व्येति. That which does not change in any linga, any vachana or any vibhakti. That does not mean that it does not have a vibhakti. Avyayas are commonly used in Napumsaka linga. We don't say it doesn't have a linga. Even if it has a linga, it doesn't change across linga. So avyaya is that which does not change. It does not mean it does not have a linga. And for practical purposes, it behaves mostly like Napumsaka linga. So in vachanas, any vachana, it does not change again. So, and purusha or vibhakti, you will have everything. It is just the single form across all attributes. Ityartha. Okay, atra samasa product I did not find iti kaschid vadati. So if you visit this is the link for all our products, digitalsanskritguru.com. Just a moment, I'll show you the you have samasa here. So samasaha, it is available as a CD and as a web version. So CD version, usually because of technological it works in Windows. So if you take the web version, it will work in all. Okay. Yes, so there is a problem. So several people have complained that the exercise this thing is not working. It was working till a couple of weeks ago, but suddenly there seems to be a technical glitch developed. The one section, okay, this self-assessment section, the scoring is not happening. Apparently a few people have complained. We are looking into it, so hopefully we'll be able to resolve it very soon. Okay, it is working, as in our local versions it is working, but somehow the online version there is some hopefully a minor glitch. We'll resolve it very soon and we'll get back to you.